सर्वमूर्ते महाकालभैराय नमः। कालभैराय ओम कां भूताय नमः। ओम भूतात्मने नमः। ओम भूतभावनाय नमः। ओम क्षत्रियाय नमः। ओम कवये नमः। ओम स्मारवासिने नमः। ओम सिद्धाय नमः। ओम सिद्धदेविदाय नमः। ओम गङ्गालरूपाय नमः। ओम काष्ठाय नमः। ओम मङ्गलरोचनाय नमः। ओम रक्तपात्राय नमः। ओम शूलवारिणे नमः। ओम जलनेत्राय नमः। ओम वरदवेदाय नमः। ओम वरुणाय नमः। ओम पाण्डवोदराय नमः। ओम प्रशान्ताय नमः। ओम शङ्करप्रियाय नमः। ओम बान्धवाय नमः। ओम अष्टमूर्तये नमः। ओम भूतराजाय नमः। ओम भूतराय नमः। ओम मुण्डिने नमः। ओम सर्वशक्तिदेवाय नमः। ओम सर्वमुद्रनाथाय नमः। ओम सर्वसद्यप्रदाय नमः। ओम गा वैद्याय नमः। ओम दुःखादुःखनिवारणाय नमः। ओम भूतज्ञे नमः। ओम सारमेयाय नमः। ओम भस्माङ्काय नमः। ओम शक्तिवत्ताय नमः। ओम श्रेष्ठराय नमः। ओम भक्तानुग्रहारिणे नमः। ओम भक्तरक्षणाय नमः।